श्री स्वामी समर्थ जय जय स्वामी समर्थ प्रेम स्वामी भक्तांनो आज आपण असा एक मंत्र श्रवण करणार आहोत फक्त शणभर थांबा हा फक्त एक मंत्र नाही ही श्री दत्तगुरू आणि श्री स्वामी समर्थांची कृपाधारा आहे जो हा मंत्र पूर्ण ऐकतो त्याच्या जीवनात गुरुकृपेचा प्रवाह सुरू होतो गुरुवारी जर तुम्ही श्रद्धेने हा मंत्र ऐकलात तर तुमचं नशीबच बदलू शकतं संकट शांत होतील मनाला समाधान मिळेल आणि जीवनात गुरूंचा हात कायमचा तुमच्या सोबत राहील हा व्हिडिओ शेवटपर्यंत पहा कारण गुरु कृपा ही अर्धवट मंत्र ऐकल्याने मिळत नाही तर ती पूर्ण ऐकल्यावरच बरसते जर तुम्हाला खरं स्वामींची कृपा अनुभवायची असेल तर आत्ता सबस्क्राईब करा कारण आजपासून तुमचं नातं गुरूंसोबत दृढ होणार आहे श्री स्वामी समर्थ दत्त गुरु कृपा करो तर असा मंत्र आहे की ओम श्री दत्तात्रेय श्री स्वामी समर्थ आहे समर्थाय गुरुकृपा च देही मे नम हा केवळ मंत्र नाही तर कृपेची थेट हा क आहे दत्तगुरु आणि श्री स्वामी समर्थ महाराज यांची एकत्र कृपा या मंत्रातून प्रकट होते हा मंत्र अर्धवट ऐकू नका पूर्ण ऐकल्यावर जीवन बदलतं श्री दत्तगुरु आणि श्री स्वामी समर्थ यांची थेट कृपा तुम्हाला मिळेल गुरुवारी किंवा दररोज सकाळी शांतपणे हा मंत्र ऐकणे किंवा जप करणे अत्यंत फलदायी ठरते हा मंत्र जपल्याने जीवनात खरे गुरुत्व मार्गदर्शन आणि आंतरिक दिशा मिळेल भक्तांच्या आयुष्यात अदृश्य शक्तीने योग्य निर्णय घेण्याची प्रेरणा येते हा मंत्र ध्यानाच्या स्थितीत नेतो मनातील अस्थिरता भीती चिंता नाहीशी होऊन आत्मविश्वास वाढतो गुरुवारी सकाळी मंत्र लावल्यास घरात पवित्रता शांतता आणि गुरुकृपेचा अनुभव येतो हा मंत्र आत्मज्ञान श्रद्धा आणि भक्तीचा दरवाजा उघडतो गुरूंच्या सानिध्यातील अनुभूती मिळते ज्यामुळे साधकाला गुरूंचा हात सदैव डोक्यावर असल्याचा अनुभव येतो स्वामी समर्थ आणि दत्तगुरु दोघांचे संरक्षण मिळाल्यामुळे नोकरी व्यवसाय घरातील तणाव आर्थिक समस्या हळूहळू दूर होतात गुरुवारी सकाळी सूर्योदयानंतर किंवा सायंकाळी दीप लावून एकशे आठ वेळा जप केल्यास मन स्थिर होते आणि गुरु कृपेचा प्रभाव वाढतो तुम्ही पाशी प्रार्थना करा की हे दत्तगुरु हे स्वामी समर्थ महाराज माझ्या जीवनात तुझी कृपा असू दे माझ्या विचारांमध्ये शुद्धता शब्दांमध्ये माधुर्य आणि कृतीत तुझं मार्गदर्शन असू दे अशी प्रार्थना करा स्वामी कृपा दत्त कृपा तुम्हाला नक्की लाभेल तुमच्या ज्या इच्छा आहेत त्या पूर्ण होतील चला तर मग या मंत्राला सुरुवात करूया तत्पूर्वी तुम्ही जर या चॅनलवरती नवीन असाल तर चॅनलला लाईक सबस्क्राईब आणि कमेंटमध्ये श्री स्वामी समर्थ श्री गुरुदेव दत्त असेल लिहा हा व्हिडिओ शेवटपर्यंत पहा ओम श्री दत्तात्रयाय श्री स्वामी समर्थाय गुरुकूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी गुरु गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय समर्थाय गुरुकृपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय समर्थाय गुरुकृपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समर्थाय गुरुकृपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समर्थाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुकूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समर्थाय गुरुकृपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समरथाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री श्री स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री श्री स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री श्री स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः श्री दत्तात्रेयाय श्री स्वामी समरथाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समर्थाय गुरुकृपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुकूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्रीदत्तात्रेयाय श्रीस्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्री स्वामी समर्थाय गुरुकृपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री श्री स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुकृपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ दत्तात्रेयाय श्री स्वामी समरथाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय श्रीस्वामी समरथाय गुरुकूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रूपं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुक्रं दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय समर्थाय गुरुकृपां दत्तं च देहि मे नमः ॐ श्री दत्तात्रेयाय स्वामी समर्थाय गुरुकृपां दत्तं च देहि मे नमः